श्री कृष्ण परब्रह्मणे नमः श्रीमद् भगवद गीता अथ प्रथमो अध्यायः अर्जुन विषादयोगः धृतराष्ट्रवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेता युयुत्सवः मामकाः पाण्डवाश्चैव किमकुर्वत संजय संजय दृष्ट्वा तु पाण्डवाणीकम् व्यूढम् दुर्योधनस्तदा आचार्यमुप सङ्गम्य राजा वचनमब्रवीत् पश्ये चाण्डुपुरुणा आचार्यमहसिञ्चमो व्यूढाम् ध्रुपदपुत्रेण तव शिष्येन धीमता अत्र सूरामहे श्वास भीमार्जुनसमायुधि ुधा नाम राजस्य ध्रुपदश्च महारदः दृष्टकेतुश्चिताना काशीराजस्य वीर्यवान् कुरुजित्कुति भोजस्य शह्यस्य युधा हनुश्च विक्रान्ता उत्तमौजा वीरवान् सौभद्रोद्रौपदेयाश्च सर्व अस्माकं तु विशिष्टाये तानि बोधद्विषोत्तमा नायका मम सैन्यश्च संज्ञातम् ताम्रविमिते भीष्मश्च कर्णश्च कृपश्च समिमिञ्जयः अश्वमाविकर्णश्च सौमदर्थिस्तदैव च अन्ये च भव शूर मधरते शक्त जीविताह नाना शस्त्र परहन्नाह सर्वे युद्ध विशारदाह अपर्यादं तदस्माकं बलं भीष्मा भीरक्षितं भीरक्षितं पर्यात्रम विदमेतेशा बलं भीमा भीरक्षितं नवं कृष्ण परमा Done.